श्रीज्ञानशक्तिमुमां दृष्ट्वा यद् दृष्टं व्योम्नि शम्भुना यच्छोक्तं ब्रह्मणा पूर्वं शरीरं तु शरीरिणां यच्चापि हसितं तेन देवेन परमेष्टिना एतत्कार्यचतुष्केण पृथिव्यां च चतुर्प्यपि प्रदीप्ताः सोमम् अदीप्तः कुमारो भासयन् दिशः परमेष्टिगुणैर्युक्तः साक्षात् रुद्र इवापरः उत्पन्नमात्रो देवानां योषितः स प्रमोहयन् कान्यादीप्त्या तथा मूर्त्या रूपेण च महात्मवान् तद्दृष्ट्वा परमं रूपं कुमारस्य महात्मनः उपानिमीषे नेत्राभ्यां तम पश्यत भामिनी विनायको विघ्नकरो गणेशनामा च भवस्य पुत्रः एते च सर्वे तव यान्तु भृत्या विनायकाः क्रूरदृशः प्रचण्डाः उच्छुष्मदानादिविवृद्धदेहः कार्येषु सिद्धं प्रतिपादयन्तः भवांस देवेषु तथा मुखेषु कार्येषु चान्येषु महानुभावात् अग्रेषु पूजां लभतेऽन्यथा च विनाशयिष्यस्यदः कार्यसिद्धिम् इत्येवमुक्त्वा परमेश्वरेण सुरैः समं काञ्चन कुम्भसंस्थः जलैस्तथा सावभिषिक्तगा राजराजेन्द्रविनायकानां दृष्ट्वाभीशश्च मानन्तु देवान्तं गणनायकं तुष्टुः प्रीतां सर्वेति शूलास्त्रस्य सन्निधौ देवायिचुः नमस्ते गजवक्त्राय नमस्ते गणनायक विनायक नमस्तेस्तु नमस्ते चण्डविक्रम नमोऽस्तु ते विघ्नकर्ते नमस्ते सर्वमेकहो नमस्ते रुद्रवक्रोत्थ प्रलम्बजठराश्रित सर्वदेव नमस्काराद्य विघ्नं कुरु सर्वदा। श्रीपार्वत्युवाच अपुत्रोऽपि लभते पुत्र न धनोऽपि धनं लभेत् यं यमिच्छेत् मनसा तं लभति मानवः एवं तदा देवै महात्मा गणनायकः अभिषिक्तस्य रुद्रस्य सोमस्यापत्यतां गतः एतस्यां यस्तिलान् भुक्त्वा भक्त्या गणपतिं नृपा एतस्त्वामिस्तिलान् भुक्त्वा भक्त्या गणपतिं नृपः आराधयति तस्यासु तुष्यते नास्ति संशयः यश्चैतत् पठते स्तोत्रं यश्चैतत् प्रणयात् सदा न तस्य विघ्नजायन्त न पापं सर्वदा नृपा।